कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितबृहवदा मोदङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यतां सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरजोजुगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणति स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभु पूजां गृहाण प्रभु। आत्मा त्वं गिरिजामतिः सहचरात् प्राणः शरीरं गृहम् उदात्तविषयोपभोगरसना निद्रा समाधिस्थितिः सञ्चारपदयो प्रदक्षिणविधि श्रोत्राणि सर्वा गिरौ यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं हितमविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्री महादेव नमः पार्वती पतये। जय।